घुम इति रेलवे स्थानकम् 1891 आगत्य विंशति निमिषम् निमिषस्य तत्र तिष्ठति यानं बहु पुरातन रेलवे स्थानकम् स्टीम इंजिन दूरे एव अस्ति किन्तु अत्र वातावरणं सम्यक् नास्ति अतः न द्रष्टुं शक्यते धूम्रः अपि अस्ति शीतलवायुः अपि अस्ति पुरातन वैगन पश्यतु पुरातन वैगन 1940 तस्मिन् वर्षे निर्माणं कृतवन्तः भूम इति स्थानम् इंडियास हाईएस्ट रेलवे स्टेशन एट 7407 फीट इज इंडियास हाईएस्ट रेलवे स्टेशन उन्नत सर्वोत्तमः उन्नतः रेलवे स्टेशन रेलवे म्यूसियम एव लघु म्यूसियम एव समयः अपि न्यूनमेव इदं सर्वं द्रष्टुं केवलं निमिषाः एव वाहनयानस्य यानचालकः दत्तवान् इदानीं तत्र मेण्टेनेन्स् चलति यानस्य जनाः अपि प्रतीक्षां कुर्वन्ति स्टेशन मध्ये इदानीम् अस्मि पश्यतु डीसेल् इञ्जिन् तः इदानीं ध्वनिः आगच्छति रेल्वे प्लाट्फार्म् रोड् समान लेवल् मध्ये एव एतत् अस्माकं स्टीम् इञ्जिन् एव इदानीं ते तत्र मेण्टेनेन्स् कुर्वन्ति भूम् इति रेल्वे स्थानकं हाय् अश्वति हाय् मिनि एतत्तु डीसेल् यानस्य ध्वनिः एव किन्तु स्टीम् इञ्जिन् यानस्य ध्वनिः घुम रेलवे म्यूजियम अस्ति